इयम् आकाशवाणी देहली वर्तते। संस्कृतवार्तायां प्रस्तुता अस्ति वार्ता शारीरिक-मानसिक-स्वास्थ्ये योगशास्त्रस्य अवदानम्। वार्ताकारः प्रोफेसर् ओमनाथ बिमली। सर्वेभ्यः श्रोतृवृन्देभ्यो मम प्रणामाः। सर्वेभ्यः श्रोतृवृन्दारकेभ्यः आर्यमिश्राः वयं जानीमः संस्कृतं नाम दैवी वाक् इत्यादि वचनैः दैवीवाक्त्वेन ज्ञाता संस्कृतभाषा आत्मनः गर्भे विविध ज्ञानपरम्पराः निदधाति इति। तासां सर्वासां परम्पराणां यथायथं विमर्शाः भवितुं शक्नुवन्ति इति वयं जानीमः। तत्र तासु वा ज्ञानपरम्परासु योगशास्त्रपरम्परायाः अपि अतितरां महत्त्वं वर्तते इत्यपि वयं जानीमः। तमेव विषयं पुरस्कृत्य मया किमप्यत्र वक्तव्यम् इत्यहम् आदिष्टः अत्र प्रवर्ते। आयुर्वेदशास्त्रे, बौद्धशास्त्रे, योगशास्त्रे च वयं जानीमः चतुर्व्यूह इति शब्दः प्रवर्तते। तत्र आयुर्वेदे रोगः, रोगहेतुः, रोगनिवारणं, रोगनिवारणोपायः इति रूपः चतुर्व्यूहः वर्तते। बौद्धशास्त्रे तु दुःखं, दुःखहेतु, दुःखनिरोधः, दुःखनिरोधोपायः इत्यादि रूपः चतुर्व्यूहः प्रवर्तते। एवमेव योगशास्त्रे हेयं, हेयहेतुः, हानं, हानोपायः इत्येवं रूपेण कश्चन विशिष्टः चतुर्व्यूहः प्रवर्तते। अत्रैव योगशास्त्रे वयम् अत्र प्रवर्तामहे। आर्याः मानवीयं जीवनम् आध्यात्मिक, आधिभौतिक, आधिदैविकेति त्रिविधेन दुःखेन परिव्याप्तं वर्तते इति सर्वेषां सामान्यः प्रथमः अनुभवः। अथ च मानवः अस्मात् त्रिविध दुःखात् सार्वकालिकीम्, आत्यन्तिकीं वा मुक्तिं, शाश्वत शान्तिं च वाञ्छतीति सर्वेषाम् अस्माकं द्वितीयः सामान्यः अनुभवः। परमत्र प्रश्नः भवति, इमां सार्वकालिकां मुक्तिम्, इमां वा शाश्वत शान्तिं मनुष्यः कथं प्राप्नुयात् इति। तत्र कः उपायः इति। अत्र दर्शनशास्त्रे, विज्ञानशास्त्रे वा सर्वत्र स्वीकृतः कार्यकारणसिद्धान्तः प्रसक्तः भवति। आधिदैविक, आधिभौतिक, आध्यात्मिकेति नाम्ना प्रथितं त्रिविधं दुःखमपि अतीतं, वर्तमानं, भविष्यत् इति भेदेन त्रिप्रकारकं भवितुमर्हति। तत्र अतीतं दुःखं भुक्तमेव, वर्तमानमपि दुःखं भुज्यमानमेव, परं भविष्यत् दुःखं हेयं भवति। अत एव हेयं दुःखम् अनागतमिति वदति योगसूत्रकारः महर्षिः पतञ्जलिः। तदिदं हेयकोटौ समागतं दुःखं यदि हातव्यम् अस्ति तर्हि तस्य कारणम् अस्माभिर्ज्ञातव्यम्। हेयस्य कारणं किमिति तत्र सूत्रकारो ब्रूते, दृष्टिदृश्ययोः संयोगो हेयहेतुः इति। प्रकृतेः पुरुषस्य च मध्ये यः संयोगरूपः सम्बन्धः वर्तते स एव हेयस्य दार्शनिकं कारणम् इत्यर्थः। परम् अस्य संयोगसम्बन्धस्य कारणं किम्? अत्र ब्रूते सूत्रकारः, तस्य हेतुरविद्या इति। यदि अविद्याया नाशो भवति तर्हि संयोगस्यापि अस्य नाशो भवति। तदभावात् संयोगाभावो हानं, तदृशेः कैवल्यम्। परम् अस्य हानोपायः कः इत्यत्र सूत्रकारो ब्रूते, विवेकख्याति अविप्लवा हानोपायः, असन्दिग्धा विवेकख्यातिरेव हानोपायः इत्ययमर्थः। सेयं विवेकख्यातिः कथमुपलब्धा भवति इति जिज्ञासायां पतञ्जलि सूत्रकारः वदति, योगाङ्गानुष्ठानात् अशुद्धिक्षये ज्ञानदीप्ति अविवेकख्यातिः इति। तत्र योगाङ्गानां यदि यथायथम् अनुष्ठानं क्रियते मनुष्येन तर्हि आत्मविषयकं ज्ञानं मनुष्यस्य प्रवर्तते। यथा यथा योगः प्रवर्तते तथा तथा आत्मविषयकज्ञाने वृद्धिर्भवति, वैशद्यं भवति इति इत्यादिभिः वचनैः योगसूत्रकारः योगाङ्गानाम् अनुष्ठानस्य आवश्यकतां प्रतिपादयति। तत्र योगाङ्गानि 8 भवन्ति इति वयं जानीमः। अस्तु, एतमेव विषयं पुरस्कृत्य वयमत्र प्रवर्तामहे। योगसूत्रकारः अथ योगानुशासनम् इति प्रथमं सूत्रं ब्रूते। वर्तमानं योगपदार्थं भाष्यकारो व्यासः विशदयन् ब्रूते, योगः समाधिः। पुनरत्र प्रश्नो भवति, समाधिः कः इति। तमेमं प्रश्नं
प्रश्नं मनसि कृत्वा आचार्यः पुनः ब्रूते स च सार्वभौमः चित्तस्य धर्मः इति। चित्तस्य सर्वासु भूमिषु वर्तमानो धर्मः समाधिशब्दस्य अर्थः इति आशयः। चित्तस्य यासु भूमिषु स समाधिरूपो धर्मस्तिष्ठति। व्यासभाष्यानुसारं स पञ्चविधो भवति। तदनुसारम् अयं समाधिरपि पञ्चविध एव भवति। तत्र प्रथमः समाधिर्भवति विक्षिप्तभूमिकः समाधि। यच्चित्तं रजोगुणप्रधानं भवति तद् विषयेषु एव वृत्तिमत् भवति। तादृशे चित्ते वर्तमानो धर्मः क्षिप्तभूमिकः समाधिर्भवति। मूढभूमिकः समाधिः द्वितीयः समाधिः। यच्चित्तं तमोगुणस्य उद्रेकात् निद्रादिवृत्तिमत् भवति तादृशे चित्ते वर्तमानो धर्मः मूढभूमिकः समाधिर्भवति। विक्षिप्तभूमिकः समाधिः तृतीयः समाधिः। यच्चित्तं सत्त्वस्य आधिक्यस्य कारणात् तत्समाददपि रजसः प्रबलमात्रायाः कारणात् अंतरा विषयान्तरवृत्तिमत् भवति तत् विक्षिप्तभूमिकं चित्तं भवति। तादृशे चित्ते वर्तमानो धर्मः विक्षिप्तभूमिकः समाधिर्भवति। एकाग्रभूमिकः समाधिः चतुर्थः समाधिः। यच्चित्तं विशुद्धसत्त्वतया एकस्मिन्नेव विषये दीर्घं कालं यावत् वृत्तिमत् भवति तत् मूढभूमिकं चित्तम् अस्ति। तादृशे चित्ते वर्तमानो धर्मः मूढभूमिकः समाधिर्भवति। निरुद्धभूमिकः समाधिः पञ्चमः समाधिः। यच्चित्तं समाप्तवृत्तिकं भवति यस्मिन् राजस्यः सात्विक्यः तामस्यश्च सर्वाः वृत्तयो अपगता भवन्ति तादृक्चित्तं निरुद्धभूमिकं भवति। तादृशे निरुद्धभूमिके चित्ते वर्तमानः समाधिः निरुद्धभूमिकः समाधिर्भवति। तत्र योगसमाधि। एतेषु पञ्चषु समाधिषु मध्ये एकाग्रभूमिकः समाधिः अथ च निरुद्धभूमिकः समाधिरिति समाधिद्वयमेव योगो भवति न तु प्रथमस्त्रिविधः समाधिरपि इति योगशास्त्ररुचिभिर्यथायथम् अवगन्तव्यम्। तदेवं समाधेर्द्वैविध्यं भवति अयोगसमाधिः योगसमाधिश्चेति। तत्र अयोगसमाधिमध्ये प्रथमे विक्षिप्तभूमिके समाधौ प्रमाता वस्तुनः सकलानां धर्माणां ज्ञानं नैव कर्तुं पारयति। तस्मात् तस्य वस्तुविषयकं ज्ञानं केवलं ज्ञानमेव भवति। विक्षिप्ते समाधौ तु चित्तस्थितेः कारणात् सः वस्तुनो विशिष्टं ज्ञानं करोति। तस्मात् तस्य वस्तुविषयकं ज्ञानं प्रकृष्टं ज्ञानं भवति इति कृत्वा प्रज्ञानं भवति। तत्र परम् अत्रापि अयं प्रमाता वस्तुनः सर्वतोवर्ति ज्ञानं न कर्तुं पारयति। अत एव सम्प्रज्ञातसमाधिं सबीजं समाधिम् असम्प्रज्ञातसमाधिं च निर्बीजं समाधिं वदति महर्षिः पतञ्जलिः सूत्रकारः। तत्र योगस्य लक्षणं ब्रुवन् सूत्रकारः वदति योगश्चित्तवृत्तिनिरोध इति। चित्तस्य वृत्तीनां निरोधः एव योगशब्दस्य अर्थः इत्याशयः। चित्तं त्रिगुणं प्राकृततत्त्वं वर्तते इति कार्यानुमानेन ज्ञायते। यदा चित्तस्य सर्वाः वृत्तयो निरुद्धाः भवन्ति तदा ध्यातुः असम्प्रज्ञातः समाधिः भवति। तस्यां च असम्प्रज्ञात अवस्थायां ध्याता पुरुषः ज्ञानमात्रः स्वरूपः सन् स्वकीये अप्रमात् निजरूपे स्थितो भवति। तदा द्रष्टुः स्वरूपे अवस्थानम् इति। एवं चित्तस्य वृत्तेः निरोधस्य कारणात् मानवः सर्वविधं स्वास्थ्यम् उपलभते। तस्मिन् सर्वविधे स्वास्थ्ये शारीरं स्वास्थ्यमपि अस्ति, मानसं स्वास्थ्यमपि अस्ति, आध्यात्मिकं स्वास्थ्यमपि अस्ति। तस्मात् एतेषां त्रिविधानां स्वास्थ्यानां यथायथम् अवाप्तये प्राचीन योगशास्त्र परंपरा योगशास्त्रस्य आवश्यकतां प्रतिपादयति। तत्र योगशास्त्रे यम नियम आसन प्राणायाम धारणा ध्यान प्रत्याहार समाधि इत्यादयः अष्ट अंगानि वर्तन्ते। तेषाम् अंगानां यथायथम् अनुष्ठानेन मनुष्यः शारीरं स्वास्थ्यमपि अवाप्नोति, मानसं स्वास्थ्यमपि अवाप्नोति, आध्यात्मिकं स्वास्थ्यमपि अवाप्नोति। यदि योगांगानां यथायथम् अनुष्ठानं मनुष्येण क्रियेत तर्हि मनुष्यः सर्वेषां स्वास्थ्यानां यथायथम् अवाप्तेः कारणात् सर्वथा मुक्तः भवति। एतादृशी मुक्तिरेव पुरुषस्य स्वरूपम् अस्ति। सा स्वरूपावस्था योगेन एव प्राप्यते। बन्धवः,
अधुना भवन्तः वार्तां शृण्वन्तः आसन्। अस्याः विषयः आसीत् शारीरिक-मानसिक-स्वास्थ्ये योगशास्त्रस्य अवदानम्। वार्ताकारः आसीत् प्रोफेसर् ओमनाथ विमली। अनेनैव अयं कार्यक्रमः सम्पन्नतां याति।